श्री रामानुजाष्टोत्तर शतनाम स्तोत्रम्। श्री रामानुज योगींद्र क्षीर कैंकर्यशालिने नमो वटुक पूर्णाय महनीय गुणाब्धये। रामानुजः पुष्कराक्षो यतीन्द्रः करुणाकरः कांतिमत्यात्मज श्रीमान् लीला मानुष विग्रहः सर्वशास्त्रार्थ तत्वज्ञः सर्वज्ञः सज्जनप्रियः नारायण कृपापात्रं श्रीभूतपुरनायकः अनघो भक्तमन्दारः केशवानन्दवर्धनः काञ्चीपूर्णप्रियसखः प्रणतार्तिविनाशनः पुण्यसङ्कीर्तनः पुण्यो ब्रह्मराक्षसमोचकः यादवापादितापार्थ वृक्षच्छेदकुठारकः अमोघो लक्ष्मणमुनिः शारदाशोकनाशनः निरन्तरजनाज्ञान निर्मोचन विचक्षणः वेदान्तद्वयसारज्ञो वरदायाम्बुदायकः पराभिप्रायतत्त्वज्ञो यामुनाङ्गुलिमोचकः देवराजकृपालब्धः षड्वाक्यार्थमहोदधिः पूर्णाय लब्धसन्मन्त्रः शौरिपादाब्ज षट्पदः त्रिदण्डधारी ब्रह्मज्ञो ब्रह्मज्ञानपरायणः रङ्गेश कैङ्कर्यरतो विभूतिद्वयनायकः गोष्ठीपूर्णकृपालब्ध मन्त्रराजप्रकाशकः वररङ्गानुकम्पात्तद्राविडाम्नाय पारगः मालाधरार्यसुज्ञातद्राविडाम्नाय तत्त्वधीः चतुःसप्ततिशिष्याढ्यः पञ्चाचार्यपदाश्रयः प्रपीतविषतीर्थाम्बः प्रकटीकृतवैभवः प्रणतार्तिहराचार्यदत्तभिक्षैकभोजनः पवित्रीकृतकूरेशो भागिनेयत्रिदण्डकः कूरेशदाशरथ्यादिचरमार्थप्रदायकः रङ्गेशवेङ्कटेशादिप्रकटीकृतवैभवः देवराजार्चनरतो मूकमुक्तिप्रदायकः यज्ञमूर्तिप्रतिष्ठाता मन्त्रतो धरणीधरः वरदाचार्यसद्भक्तो यज्ञेशार्तिविनाशकः अनन्ताभीष्टफलतो विठ्ठलेन्द्रप्रपूजितः श्रीशैलपूर्णकरुणालब्धरामायणार्थकः प्रपत्तिधर्मैकरतो गोविन्दार्यप्रियानुजः व्याससूत्रार्थतत्त्वज्ञो बोधायनमतानुगः श्रीभाष्यादिमहाग्रन्थकारकः कलिनाशनः अद्वैतमतविच्छेत्ता विशिष्टाद्वैतपारगः कुरङ्गनगरीपूर्णमन्त्ररत्नोपदेशकः विनाशिताखिलमतःशेषीकृतरमापतिः पुत्रीकृतशठारातिशठारात्रिणमोचकः भाषादत्तहयग्रीवो भाष्यकारो महायशाः पवित्रीकृतभूभागः कूर्मनाथप्रकाशकः श्रीवेङ्कटाचलाधीशः शङ्खचक्रप्रदायकः श्रीवेङ्कटेशश्चचुरः श्रीरमासखदेशिकः कृपामात्रप्रसन्नार्यो गोपिकामोक्षदायकः समीचीनार्यसच्चिष्यः सत्कृतो वैष्णवप्रियः कृमिकण्ठनृपध्वंसी सर्वमन्त्रमहोदधिः अङ्गीकृतान्ध्रपूर्णाख्यः सालग्रामप्रतिष्ठितः श्रीभक्तग्रामपूर्णेशो विष्णुवर्धनरक्षकः बौद्धध्वान्तः सहस्रांशुः शेषरूपप्रदर्शकः
नगरीकृत वेदाद्रिर्डिल्लीश्वर समर्चितः नारायण प्रतिष्ठाता संपत्पुत्र विमोचकः संपत्कुमार जनकः साधुलोक शिखामणिः सुप्रतिष्ठित गोविंद राजः पूर्ण मनोरथः गोदाग्रजो दिग्विजेता गोदाभीष्ट प्रपूरकः सर्वसंशय विच्छेत्ता विष्णुलोक प्रदायकः अव्याहत महत्वर्त्मा यतिराजो जगद्गुरुः एवं रामानुजार्यस्य नाम्नामष्टोत्तरं शतम् यः पठेच्छृणुयाद्वापि सर्वान् कामानवाप्नुयात् यदान्ध्रपूर्णेन महात्मनेदम् स्तोत्रम् कृतम् सर्वजनावनाय तज्जीवभूतम् भुवि वैष्णवानाम् बभूव रामानुजमानसानाम्।